उक्तस्य ईश्वरेण तादृश्यं वर्तते तदेव अत्र वेदे उक्तं वर्तते। तत्र एकत्ववादाः वेदे वर्तमानाः सर्वेपि भेदप्रतिपादकाः न किन्तु तादृशप्रतिपादकाः इति उक्तम्। इदानीं किम् उच्यते? इदानीं किम् उच्यते? सादृश्यमेव प्रतिपाद्यते उपनिषदि, न तु एकत्वम्। अनेन सांख्याः किं वक्तुम् इच्छन्ति? बहवः जीवात्मानः तत्र सेश्वर सांख्याः एतेषां पक्षे ईश्वरः अस्ति। ईश्वरः अस्ति चेदपि तस्य ईश्वरस्य जीवानाञ्च भेद एव इति वदन्ति। तथा भगवता वासुदेवेनाप्युक्तं गीतावचनमपि वर्तते। इदं ज्ञानम् उपाश्रित्य मम साधर्म्यम् आगताः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च इति। तत्र मम साधर्म्यम् आगताः इत्यस्ति। तत्त्वज्ञानं येषां भवति ते मम साधर्म्यं प्राप्नुवन्ति इत्येव उक्तमस्ति तत्र। अतः ईश्वरेण सह जीवानाम् एकत्वं न भवत्येव। यत्तु ममैवांशो जीवलोके जीवभूतः सनातनः इति भगवद्वचनं तत् स्वामिभृत्य भावपरम् इति। ममैवांशो जीवलोके जीवभूतः सनातनः इति तत्र जीवस्य भगवद् अंशत्वम् उक्तमस्ति। जीवस्य भगवद् अंशत्वम् उक्तमस्ति। तत् कथं संगच्छते इति चेत् अंशांशि भावः स्वीक्रियते वा? जीवः ब्रह्मणः ईश्वरस्य अंशो वा इति चेत् तत्र अंशत्वं नाम सांख्याः वदन्ति। सांख्या नाम सेश्वर सांख्याः वदन्ति अयम् अंशांशि भावः स्वामिभृत्य भावरूपः। तत्र उदाहरति यथा खलु अमात्याः राज्ञः अंशाः व्यपदिश्यन्ते तथा जीवोऽपि ईश्वरांशः इत्युच्यते। स्पष्टम्। अमात्याः राज्ञः अंशाः व्यपदिश्यन्ते तथा जीवोऽपि ईश्वरांशः व्यपदिश्यते। अन्यथा ममैवांशो जीवलोके जीवभूतः सनातनः इति सनातनत्वं जीवे श्रुतं। यदि तत्र अभेदः स्वीक्रियते, अंशशब्देन अभेदः स्वीक्रियते, तर्हि किम् आयाति? जीवत्वं नश्यति चेत् जीवः अनित्यः भविष्यति। इदानीं जीवः वर्तते, मुक्तिदशायाम् ईश्वरेण अभिन्नो भवति इति यदि स्वीक्रियते तर्हि जीवत्वम् अनित्यमिति आयाति। जीवत्वम् अनित्यं चेत् सनातनः इति भगवतः वचनं जीवस्य सनातनत्ववचनम् अयुक्तं स्यात्। एवमेव श्रीविष्णुपुराणे विभेदजनके अज्ञाने नाशमात्यन्तिकं गते आत्मनो ब्रह्मणो भेदम् असंतं कः करिष्यति इति वर्तते। विभेदजनके अज्ञाने इति छेदः। अज्ञानं तावत् विभेदजनकम्। अज्ञाने सति भेदः ज्ञायते। इदम् अज्ञानम् आत्यन्तिकं नाशं प्रति यदा गतं भवति तदानीम् आत्मनो ब्रह्मणो भेदम् असंतं कः करिष्यति। यदा अज्ञानं भवति तदा आत्मनः ब्रह्मणः च परस्परं भेदः ज्ञायते। अज्ञानं नष्टं चेत् भेदः न भवति इति तत्र उक्तमस्ति। तस्य कोऽर्थः इति चेत् तेषाम् अयमेव अर्थः लिख्यते इति।
वैलक्षण्यम् आत्मनः ब्रह्मणश्च अन्यत्वम् अत्यन्तम् अविद्यमानमेव अज्ञाननिमित्तम् अज्ञाने विनष्टे स्वयमेव विलीयते तत्र आत्मनः ब्रह्मणश्च वैलक्षण्यं किं रूपम् अन्यत्वरूपम् ಅದು ತತ್ ಅತ್ಯಂತಂ ಅವಿದ್ಯಮಾನಮೇವ ಅತ್ಯಂತಂ ಅನ್ಯತ್ವಂ ನಾಸ್ತಿ ಅಜ್ಞಾನೇನ ಉಭಯೋಃ ಅತ್ಯಂತಂ ವೈಲಕ್ಷಣ್ಯಂ ಜ್ಞಾಯತೆ ತತ್ರ ಕಶ್ಚನ ಗುರುಃ ವರ್ತತೆ ಶಿಷ್ಯಃ ವರ್ತತೆ ತತ್ರ ಶಿಷ್ಯಃ ಕಿಂ ಚಿಂತಯತಿ ಗುರೋಃ ಮಮ ಚ ಅತ್ಯಂತಂ ವೈಲಕ್ಷಣ್ಯಂ ಅತ್ಯಂತಂ ವೈಸಾದೃಶ್ಯಂ ಅಸ್ತಿ विसदृशत्वम् अस्ति इति चिन्तयति यदा तु इदम् अज्ञानं गच्छति तदानीं गुरुणा साकं भेदः गमिष्यति एवम् अज्ञाननिमित्तम् अविद्यमानमेव अन्यत्वम् अज्ञाननिमित्तम् इदं किमस्ति वैलक्षण्यम् वैलक्षण्यम् आत्मनो ब्रह्मणश्च अन्यत्वम् तत्र वाक्यं समाप्यते इदम् अत्यन्तम् अविद्यमानमेव अज्ञाननिमित्तम् इदं नास्त्येव अथवा अत्यन्तम् अन्यत्वम् अविद्यमानम् अत्यन्तम् अन्यत्वं नास्ति अत्यन्तं वैलक्षण्यं नास्ति अज्ञाने विनष्टे स्वयमेव विलीयते इति तदेव अत्र विस्पष्टञ्च परापरपुरुषयोर्भेदः गीतादिषु उपदर्शितः परपुरुषस्य अपरपुरुषस्य च वस्तुतो भेदः वर्तते परन्तु अत्यन्तम् अन्यत्वं वैलक्षण्यं नास्ति परन्तु भेदः वर्तते उत्तमः पुरुषस्तु अन्यः परमात्मा इति उदाहृतः यो लोकत्रयमाविश्य बिभर्ति अव्यय ईश्वरः उपद्रष्टा अनुमन्ता च कर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तः देहेऽस्मिन् पुरुषः परः इति इदं वाक्यं परमात्मपरतया व्याख्यानं क्रियते शास्त्रदीपिकायाम् उपद्रष्टा अनुमन्ता च कर्ता भोक्ता महेश्वरः परमात्मेति चापि युक्तः देहेऽस्मिन् पुरुषः परः इति जीवात्मपरतया व्याख्यानं वर्तते इदं परमात्मपरतया व्याख्यायते उपद्रष्टा अनुमन्ता च कर्ता भोक्ता महेश्वरः इति अलम् अतिदूरं गत्वा तस्मात् प्रकृत्युपादाना इयं प्रपञ्चसृष्टिः प्रकृत्युपादाना इति न अनुपादान उपालम्भः एवञ्च अनुपादान उपालम्भः नाम उपादान विषयस्य उपालम्भः न कर्तव्यः उपादान विषयक निंदा न कर्तव्या इति सांख्यमतम् अत्र विधीयते सेश्वर सांख्यमतं वा निरीश्वर सांख्यमतं वा भवतु अत्र अयं निर्णयः भवति कथं खलु एकरूपा प्रकृतिः नर पशु तिर्यक् भेद भिन्नं प्रपंचम आरभते एकरूपा प्रकृतिः नर पशु पति तिर्यक् भिन्नं प्रपंचम कथम आरभते न हि अविलक्षणं कारणं विलक्षणं कार्यं निर्मातुमर्हति कार्यं तावत् अविलक्षणं भवति कारणं तावत् अविलक्षणं भवति कार्यं तावत् विलक्षणं भवति कथं वैदुमर्हति तत्र एवं वक्तव्यं क्षेत्रज्ञगत धर्माधर्म सहाय वैचित्र्यात् क्षेत्रज्ञाः संसारिणः तेषां धर्माधर्मो भवतः पुण्यपापे भवतः धर्माधर्म रूप सहाय वैचित्र्यात् धर्माधर्म सहाये धर्माधर्म रूप सहाये वैचित्र्यमस्ति पुण्यपाप वैचित्र्यात् अत्र वैचित्र्यं भवति क्षेत्रज्ञगत धर्माधर्म सहाय वैचित्र्यात् अत्र वैचित्र्यं भवति इति चेत् न अंतःकरण वृत्तित्वात् धर्माधर्मयोः
धर्माधर्म तत्र क्षेत्रज्ञाः जीवाः तेषु धर्माधर्मो वर्तेते तयोः धर्माधर्मयोः वैचित्र्येण सृष्टौ वैचित्र्यं भवति प्रकृतिस्तावत् एकरूपा एतत् सहाय वैचित्र्येण सृष्टि वैचित्र्यं भवति इति वक्तव्यं चेत् तत्र वदति भवतां मते अंतःकरणं बुद्धिः महत्तत्वम् इति किञ्चित् तत्त्वम् उच्यते तत्रैव धर्माधर्मो विद्येते भवतां मते बुद्ध्यादयः अष्टौ भावाः अंतःकरणस्यैव इति तेषां मतं बुद्धि सुख दुःख इच्छा द्वेष प्रयत्न धर्म अधर्माः सर्वेपि अंतःकरणे वर्तन्ते इति भवतां मतम् अंतःकरणं तावत् कार्यवर्ग अंतःपाति कार्यवर्गे अंतःकरणं वर्तते सर्वस्य महदादेः कार्यस्य प्राकृत प्रतिसंचरे प्रकृतो विलीनत्वा धर्माधर्मापि तस्याम् अवस्थायाम् अविद्यमाना वेवेति न तद्बलेन वैचित्र्यम् तत्र वदति महत्तत्वे अंतःकरणं नाम महत्तत्वं कार्यवर्गे अंतर्भवति किल कार्यवर्गे अंतर्भवति महदादिकं सर्वमपि कार्यं प्राकृत प्रतिसंचरे प्रतिसंचरण प्रलयः प्राकृत प्रलये प्रकृतौ सर्वमपि लीनं तर्हि धर्माधर्मावपि तदानीं न भवतः महदेव नास्ति चेत् महत्पदार्थे महत्तत्वे वर्तमानौ धर्माधर्मौ कुत्र स्यात् अतः धर्माधर्म बलेन वैचित्र्यम् इति वक्तुं न शक्यते महदादि विकारारम्भे च अस्याः किं कारणं महदादि विकारस्य आरम्भे च अस्याः किं कारणं महदादि विकारारम्भे च अस्याः किं कारणं स्वरूपमेवेति चेत् सर्वदा आरम्भ प्रसंगः ततः प्रलय अनुपपत्तिः महदादि विकारारम्भे च अस्याः किं कारणं महदादि विकारः प्रकृतितः भवति किं कारणं तत्र महदादि विकारः प्रकृतितः केन कारणेन भवति इति चेत् प्रकृतिस्वरूपमेव कारणम् इति चेत् प्रकृतिस्वरूपं सर्वदा अस्ति किल सर्वदा महदादि विकारस्य प्रवृत्तिः स्यात् उत्पत्तिः स्यात् तर्हि कदापि प्रलयः न स्यात् तथा सति प्रलयः कदापि न स्यात् ईश्वरेच्छया विक्रियते इति चेत् ईश्वरस्य इच्छया अयं विकारः भवति इति चेत् न ईश्वरस्य समस्त क्लेशरहितस्य अपास्त समस्त कामस्य इच्छा संभवात् ईश्वरस्य इच्छया प्रकृतो विकारः भवति ईश्वरस्य इच्छया प्रकृतो विकारः भवति इत्युक्तौ तदपि नास्ति ईश्वरस्य कोऽपि क्लेशः नास्ति तत्र क्लेशाः नाम के इति तत्र उक्तमस्ति तत्र क्लेशकर्म विपाकाशयैः इत्यस्ति किल अत्र क्लेशशब्दार्थः उक्तः वर्तते अत्र ईश्वरस्य अपास्तसमस्तकामत्वं स्वीक्रियते ईश्वरः कामनारहितः अपास्तसमस्तकामः नाम तत्र समस्तकामः इति शब्दः वर्तते तत्र कामशब्दः काम्यमानपरः सर्वं काम्यमानं तेन अवाप्तम् इत्यर्थः अपास्त समस्त काम इति शब्दः अत्र वर्तते तत्र कामशब्दः इच्छापरः अस्य कापि इच्छा नास्ति तस्य इच्छा कथं संभवति इच्छायाश्चापि अंतःकरणधर्मत्वात् अपि च इच्छापि अंतःकरणधर्मः प्रलयकाले इच्छा कुत्र अस्ति प्रलयकाले इच्छापि नास्ति इति किंच प्राकृते प्रलये प्रकृति मात्रम् आत्मानश्च केवलम् अवतिष्ठन्ते सर्वे च आत्मानः निर्विशेषाः सर्वेषां चैतन्यमात्र रूपत्वात् भवतां मते प्राकृत प्रलय काले प्रकृतिः वर्तते इति स्वीक्रियते आत्मानश्च स्वीक्रियन्ते अत्र ये आत्मानः सन्ति
ते सर्वेपि आत्मानः निर्विशेषाः निर्विशेषाः नाम एतेषां वैलक्षण्यं किमपि नास्ति निर्विशेषो नाम निर्गुणाः इत्यर्थो न एते चैतन्यरूपाः आत्मानः विशेषरहिताः परस्परं भेदकाः ये आकाराः तदाकाररहिताः तदेव अत्र उच्यते सर्वे च आत्मानः निर्विशेषाः सर्वेषां चैतन्यमात्ररूपत्वात् सर्वेषाम् आत्मनां चैतन्यमात्ररूपत्वात् न च धर्माधर्मकृतं वैलक्षण्यम् आत्मनां संभवति धर्माधर्माभ्याम् आत्मसु वैलक्षण्यम् अस्य आत्मनः एते धर्माः सन्ति एते अधर्माः सन्ति अस्य आत्मनः एते धर्माः अधर्माश्च सन्ति इति वक्तुं न शक्यते धर्माधर्मयोः अन्तःकरणधर्मत्वात् अंतःकरणे हि धर्माधर्मो वर्तेते आत्मसु वैलक्षण्यं किमपि नास्ति अंतःकरणवृत्तित्वात् तस्य च तदानीम् अभावात् अंतःकरणं तु प्रकृतप्रलयकाले नास्ति तर्हि कथं तत्र सृष्टौ वैलक्षण्यं जातं प्रथमः प्रश्नः वर्तते एकरूपा प्रकृतिः नर पशु तिर्यक् भेद भिन्नं प्रपंचम कथम आरभते इति प्रश्नः तिष्ठति एवञ्च धर्माधर्मरहितेषु निर्विशेषेषु पुरुषेषु अवस्थितेषु सर्गकाले प्रकृतिः शरीरारम्भेण आत्मनो बध्नाति इति चेत् तत्र धर्माधर्मरहितेषु निर्विशेषेषु पुरुषेषु अवस्थितेषु एवम् उच्यते पुरुषाः धर्माधर्मरहिताः निर्विशेषाः पुरुषाः धर्माधर्मरहिताः निर्विशेषाः सृष्टिकाले कथं वैलक्षण्यम् इति प्रश्नः तत्र एवम् उच्यते सृष्टिकाले धर्माधर्मो न भवतः कुतः अंतःकरणमेव नास्ति चेत् धर्माधर्मो कुत्र आगतौ अंतःकरणमेव नास्ति चेत् धर्माधर्मो नस्तः मास्तु पुरुषाः निर्विशेषाः एव भवन्तु तथापि प्रकृतिः स्वयमेव शरीरम् आरभ्य बध्नाति इति चेत् धर्माधर्मसाहाय्यं नास्ति प्रकृतिः स्वयमेव किं करोति देवदत्त यज्ञदत्तादयः नामानि तत्र पुरुषाः ये सन्ति जीवाः ये सन्ति तेषां कृते शरीरं दत्त्वा तान् जीवान् बध्नाति अकारणमेव बध्नाति इति यदि उच्यते तर्हि वदति ये पूर्वसृष्टौ मुक्ताः ये च अमुक्ताः तान् सर्वान् बध्नीयाद् अविशेषात् ये मुक्ताः सन्ति ये अमुक्ताः सर्वेषामपि बन्धः भवतु प्रकृतिः किं करोति प्राकृतसृष्टौ धर्माधर्मनिरपेक्षमेव सर्वान् जीवान् बध्नाति बन्धनं नाम शरीरसम्बन्धः शरीरं दत्त्वा बध्नाति इति यदि उच्यते तर्हि पूर्वसृष्टौ ये मुक्ताः तानपि पुनः बध्नीयात् किं वक्तव्यं भवता तेषां तादृशपुण्यं पापं वा नास्ति किमर्थं शरीरसम्बन्धः तेषां शरीरसम्बन्धप्रति पुण्यपापयोः अपेक्षा वर्तते इति वक्तव्यं भगवान् पुण्यपापनिरपेक्षमेव प्रकृतिः शरीरसम्बन्धं ददाति इत्युक्तौ मुक्तानपि बध्नातु इति प्रश्नः तथा ये अश्वमेधम् अनुष्ठाय फलम् अभुक्त्वा पूर्वसृष्टौ स्थिताः ये च ब्रह्महत्याकारिणः तेषां सर्वेषाम् ऐकविध्यमेव स्यात् केच अश्वमेधं अत्र एकः श्लोकः वर्तते किल अन्तरं यादृशं लोके ब्रह्महत्याश्वमेधयोः न्यायप्रकाशे वर्तते ब्रह्महत्या अश्वमेधयोः महत् अन्तरं कुतः ब्रह्महत्या तु अत्यन्तं जघन्यं पापम् अश्वमेधस्तु अत्यन्तम् उत्कृष्टं प्रायश्चित् तरति ब्रह्महत्यां योऽश्वमेधेन यजते अस्ति किल अत्र वदति कश्चन
अश्वमेधम् अनुष्ठितवान् फलं न जातं शरीरं गतम् इदानीं पुनः शरीरं जायते शरीरारम्भाय धर्माधर्मयोः अपेक्षा नास्ति किल धर्माधर्मयोः अपेक्षा नास्ति चेत् धर्माधर्मयोः अपेक्षा नास्ति चेत् तस्य अन्यः पुरुषः ब्रह्महत्यां कृतवान् उभयोरपि एकविध एव शरीरसम्बन्धः स्यात् पूर्वकृतं पुण्यं पूर्वकृतं पापञ्च नष्टमेव पूर्वकृतयोः धर्माधर्मयोः नष्टत्वात् इत्यस्य कोऽर्थः अंतःकरणगतौ किल धर्माधर्मौ अंतःकरणमेव नष्टं चेत् धर्माधर्मौ कुत्र स्याताम् तत्र सांख्यः स्वमतं व्यक्तीकरोति ननु नाशो नाम नात्यन्ताभावः किन्तु कारणे कार्याणां तिरोभावमात्रं विनाशः उत्पत्तिरपि विद्यमानानामेव कारणे कार्याणाम् आविर्भावमात्रं न हि अत्यन्त असताम् उत्पत्ति संभवति शशविषाणस्यापि उत्पत्ति प्रसंगात् असदुत्पत्तौ च सर्वत्र सर्वं स्यात् नियमो न स्यात् तन्तुभ्यः पटः मृत्तः घटः इति यथाहुः असदकरणात् उपादानग्रहणात् सर्वसंभवाभावः शक्तस्य शक्यकरणात् कारणभावाच्च सत्कार्यम् इति तत्र पूर्वपक्षी पृच्छति नाशो नाम अत्यन्ताभावः न अत्यन्तं गच्छति इति न नाशशब्देन अत्यन्तम् अभावः न विवक्षितः कारणे कार्याणां तिरोभावमात्रं कारणे कार्याणां तिरोभावः नाम मरञ्जि पोरदु कारणे कार्याणां तिरोभावमात्रं पूर्वं घटः आसीत् घटो नष्टो नाम कोऽर्थः अयं घटः स्वकारणे मृत्पिण्डे तिरोहितः जातः इति अयमेव सत्कार्यवादः उत्पत्तिर्नाम पूर्वं तिरोहितानां विद्यमानानामेव आविर्भावः नूतनं किञ्चित् न उत्पद्यते यत् जातं तत् न नश्यति तिरोभावं गच्छति इति न हि अत्यन्त असताम् उत्पत्तिः असत्कार्यवादः खण्ड्यते अत्यन्तम् असत् घटाख्यं वस्तु उत्पद्यते इति नैयायिकाः वदन्ति अयुक्तम् अत्यन्तम् असत् उत्पद्यते चेत् शशविषाणमपि उत्पद्यताम् शशविषाणमपि अत्यन्तम् असदेव तस्यापि उत्पत्तिः स्यात् असत् उत्पद्यते चेत् सर्वत्र सर्वं स्यात् नियमो न स्यात् असत् उत्पद्यते चेत् मृत्पिण्डे वर्तमानः घटः उत्पद्यते मृत्पिण्डे अविद्यमानः घटः उत्पद्यते चेत् अविद्यमानत्व अविशेषात् अयं घटः मृत्पिण्डे यथा अविद्यमानः तन्तुषु अपि अविद्यमानः एव तन्तुषु अपि घटः जायताम् इति असदुत्पत्तौ च सर्वत्र सर्वं स्यात् नियमो न स्यात् तन्तुभ्यः पटः मृत्तः घटः इति नियमः न स्यात् अविद्यमानत्व अविशेषे सर्वस्मात् जायताम् इति यथाहुः इदं सांख्यकारिकाय्यम् असद् अकरणात् यद् न विद्यते तस्य करणं नास्ति उपादानग्रहणं नाम उपादाने सत्येव उपादानस्य ग्रहणं वर्तते मृतः सर्वत्र अन्वयः वर्तते ग्रहणम् उपादानग्रहणात् उपादानस्य मृदः ग्रहणं वर्तते मृदः एव ग्रहणं क्रियते तन्तूनां ग्रहणं न क्रियते सर्वसंभवाभावात् सर्वेषां संभवः कथं भवितुमर्हति यदि असत्कार्यवादः स्वीक्रियते सर्वेषां सर्वस्मात् संभवः भवितुमर्हति तथा नास्ति शक्तस्य शक्यकरणात् तत्र यदि तत्र असत्कार्यवादः स्वीक्रियते
असत्कार्यवादः स्वीक्रियते तर्हि अशक्तमपि कुर्यात् मृदपि पटं कुर्यात् शक्तस्य शक्यभावात् शक्यकरणात् कारणभावाच्च सत्कार्यं कारणे भावाच्च कारणे मृदि भावाच्च कार्यं सत् इति स्वीक्रियते तथा न सतो विद्यते भावः न भावो विद्यते सतः इति न असतः विद्यते भावः असतः अविद्यमानस्य भावो नास्ति सांख्यमतरीत्या अर्थवर्णनमिदं नाभावः विद्यते सतः सत्पदार्थस्य अभावो नास्ति नाशो नास्ति इति भगवद्वासुदेव वचनं तस्मात् प्रलये धर्मादेः शक्त्यात्मना अवस्थितत्वात् तद्वशेन युक्तं सृष्टिवैचित्र्यं प्रलयकाले एते सर्वेपि पदार्थाः धर्मः नास्ति इति त्वया उक्तं प्रलयकालेपि धर्मः वर्तते अन्तःकरणमेव नास्ति धर्मः कुत्र वर्तते इति पृष्टं धर्मः अपि वर्तते प्रलयकाले शक्त्यात्मना वर्तते सूक्ष्मतया वर्तते इत्यर्थः यथा मृत्पिण्डावस्थायां घटः घटात्मना नास्ति सूक्ष्मतया वर्तते इति तस्मात् प्रलये धर्मादेः शक्त्यात्मना अवस्थितत्वात् तद्वशेन युक्तं सृष्टिवैचित्र्यं नैतदेवं एतावत् प्रश्नः कृतः सांख्येन पुनः न हि मृत्पिण्डावस्थायां वा कपालावस्थायां वा घटरूपं दृश्यादर्शनविरोधात् मृत्पिण्डावस्थायां घटरूपं नाम घटाख्यं रूपं घटस्य रूपम् इति विग्रहो नास्ति घटाख्यं रूपं घटाख्यं वस्तु मृत्पिण्डावस्थायां वा कपालावस्थायां वा नास्ति मृत्पिण्डावस्था पूर्वावस्था कपालावस्था उत्तरावस्था उभयत्रापि घटः नास्ति दृश्य अदर्शन विरोधात् दृश्य अदर्शनं नाम योग्यानुपलब्धिः दृश्य अदर्शन विरोधात् यत्तु नासतो विद्यते भावः इति वचनं नासतो विद्यते भावः नाभावो विद्यते सतः इति तत् आत्माभिप्रायम् आत्मविषये तत्र उच्यते नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः इत्यादिकं तत्र उक्तमस्ति नासतो विद्यते भावः इति वचनं तद् आत्माभिप्रायं सत्कार्यवादाभिप्रायं नास्ति आत्मनित्यत्वं प्रतिपादयितुम् उपक्रान्तमेव अनेन उच्यते न अविद्यमानस्य आत्मनः उत्पत्तिः न विद्यमानस्य विनाशः अविद्यमानः आत्मा उत्पद्यते विद्यमानः आत्मा विनश्यति इति उभयमपि नास्ति अविद्यमानः आत्मा उत्पद्यते विद्यमानः आत्मा नश्यति इति उभयमपि असाधु इति तत्र वदति भगवान् विनाश सर्वे एव आत्मानः अनुत्पत्ति विनाश धर्माणः नित्याः इति अतएव श्रुतिः वदति अनुच्छित्ति धर्म इति अविनाशी वा अरे अयम् आत्मा अनुच्छित्ति धर्म इत्युच्यते अस्माकं सिद्धान्ते अविनाशी इत्यनेनैव आत्मनः नित्यत्वम् उक्तं किल अनुच्छित्ति धर्म इति पदं किमर्थम् इति पृष्ट्वा आत्मा यथा नित्यः तस्य धर्मोऽपि नित्यः तत्र वर्तमानं ज्ञानमपि नित्यम् अन्यथा अविनाशी वा इत्यनेनैव तत् ज्ञातं किल इति वदन्ति नत्वे पूर्वत्र हि नत्वेवाहं जातु नासं नत्वं नेमे जनाधिपा न चैव न भविष्यन्तः न चैव न भविष्यामः सर्वे वयमतः परम् इति आत्मनित्यत्वं प्रतिपादयितुम् उपक्रान्तमेव अनेन उच्यते न अविद्यमानस्य आत्मनः उत्पत्तिः न विद्यमानस्य विनाशः सर्वे एव आत्मानः अनुत्पत्ति विनाश धर्माणः उत्पत्तिश्च
विनाशश्च उत्पत्ति विनाशौ धर्मौ येषान्ते उत्पत्ति विनाश धर्माणः न उत्पत्ति विनाश धर्माणः अनुत्पत्ति विनाश धर्माणः इति विग्रह न पुनः कार्यजातस्य सर्वस्य नित्यत्वाभिप्रायं कार्यजातं सर्वं नित्यम् इति अभिप्रायेण भगवता तत् न कथितम् असर्वगतत्वात् अनुपलब्धि विरोधाच्च इत्युक्तम् असर्वगतत्वात् कार्यं सर्वम् असर्वगतम् आत्मा तु सर्वगतः कार्यं सर्वम् असर्वगतम् असर्वगतं तावत् नित्यं न भवति व्यापकं तु नित्यं भवति असर्वगतम् अनुपलब्धि विरोधाच्च अनुपलब्धि विरोधनं कार्यं न नश्यति कार्यं नोत्पद्यते इत्युक्तत्र अनुपलब्धि विरोधः अनुपलब्ध्या विरोधः योग्यानुपलब्धि पराहतः कार्यम् उत्पद्यमानं दृश्यते कार्यं नश्यत दृश्यते इति यदि परम् उपादान उपादेयोः अभेदम् आश्रित्य मृदात्मना आदौ घटः व्यवस्थितः इत्युच्यते न च तावता कार्यसिद्धिः उपादान उपादेयोः अभेदः स्वीक्रियते अस्माभिस्तु किम् उक्तम् अस्माभिः सांख्यैः उपादानं पूर्वमस्ति तत्र घटः शक्त्यात्मना वर्तते इत्युक्तं परन्तु उपादान उपादेयोः अभेदः स्वीक्रियते सांख्येन अभेदः स्वीकृतश्चेदपि तस्य आविर्भावपक्षः तस्य अभिव्यक्तिपक्षः पूर्वं घटः आसीत् इति सांख्यमतम् इदानीम् उच्यते मृत्पिण्डस्य घटस्य च अभेदः पूर्वं घटात्मना मृत्पिण्डः नासीत् घटात्मना मृत्पिण्डः पूर्वं नासीत् इदानीमेव अस्ति परन्तु मृत्पिण्डः पूर्वम् आसीत् किल तर्हि घटः आसीदेव मृत्पिण्डात्मना घटः आसीदेव इति उच्यते न च तावता कार्यसिद्धिः तथापि कार्यं पूर्वम् अस्ति इति वक्तुं न शक्यते न हि मृदवस्थेन घटेन उदकाहरणं क्रियते मृदवस्थेन घटेन उदकाहरणं न क्रियते तथा धर्माधर्मौ अपि धर्माधर्मौ स्वरूपेण अविद्यमानौ प्रकृत्यात्मना स्थितौ इति उच्यते चेदपि तेन धर्मेण अधर्मेण वा कार्यं न सिद्ध्यति धर्माधर्मयोः किं कार्यं सृष्टिवैचित्र्यं विचित्र सृष्टि हेतुत्वं तत्सर्वं कथं भवति धर्माधर्म स्वरूपेण अवस्थाने एव सृष्टिवैचित्र्यं भवति सृष्टिवैचित्र्यं भवितुमर्हति धर्माधर्मयोः प्रकृत्यात्मना अवस्थाने किं प्रयोजनं पश्यतु घटः घटात्मना अस्ति चेत् उदकाहरणं कर्तुं शक्यते घटः मृदात्मना अस्ति चेत् तेन किं प्रयोजनं न कार्याय पर्याप्ता इति न तद्वशेन वैचित्र्यसम्भवः लोके पश्यतु आभरणं स्थाप्यते तत्र स्त्रीणां विवाहकाले आभरणं दीयते किल आभरणं दीयते प्राचीनकाले एवम् आसीत् तत्र 5 सवरन् 10 सवरन् अथवा कदाचित् अतिशक्तिरस्ति 12 13 20 पर्यन्तं भवेत् इदानीं संख्या तु न्यूना जाता तावत् न पृच्छते अर्ध किलो तत्र अधिकं जातम् अत्र तु न्यूनं जातं किमर्थं 10 15 20 इत्यादिकं किमर्थं प्रष्टव्यं तत्र किलो पर्यन्तं किलो कुर्वन्ति पश्यतु कस्यचित् सविधे स्वर्णं तावत् दृढरूपेण वर्तते स्वर्णं वर्तते तद् बहु विवाहकाले कन्यां कनकसम्पन्नाम् इत्युक्तौ हस्ते स्वर्णमुद्रिकाः दत्वा प्रेष्यते चेत् किं वैशिष्ट्यं कार्यं भवति वा तत् आभरणरूपेण परिणतमेव प्रेषणीयं भवति किल परन्तु इदानीन्तनकाले स्वीकुर्युर्नाम यदि अधिकं दीयते चेत् को वा किं वक्ष्यते सामान्यतः तथा न क्रियते न स्वकार्याय पर्याप्तौ इति न तद्वशेन वैचित्र्यसम्भवः एवञ्च धर्माधर्मौ सृष्टेः प्राक् स्वरूपेण
धर्माधर्म स्वरूपेण न स्तः प्रकृत्यात्मना स्तः इत्युक्तौ को लाभः कार्यकर्तुं तु नास्ति किल प्रमाणमपि महदादिक्रमेण प्रकृति परिणामे किंचित नास्ति महदादिक्रमेण प्रकृतिः परिणमति इत्यत्र किमपि प्रमाणं नास्ति परिणमते इति प्रयोगोऽपि साधुः नमु धातु परस्मैपदी भवति परिणमति इत्येव वक्तव्यं परन्तु परिणमते इति प्रयोगः कर्मकर्तृस्थले भवति कर्मकर्तृस्थले तत्र यक् न भवति नमु धातोः न दुहस्नुनुमाम् इति सूत्रमस्ति किल तेन सूत्रेण अत्र नम्यते इति न भवति कर्मकर्तरि प्रयोगे अतः परिणमते इति प्रयोगोऽपि प्रामाणिकः सामान्यतः परस्मैपदी अयं धातुः परिणमति इति प्रकृतिः महदादिक्रमेण परिणमति इत्यत्र प्रमाणं किमपि नास्ति कपिलः उक्तवान् किल पुरुषवचसां प्रमाणान्तर अगोचरार्थे प्रमाणत्व असंभवात् पुरुषवचांसि कथं प्रमाणानि भवन्ति प्रमाणान्तर अगोचरे अर्थे ये पदार्थाः प्रमाणान्तर अगोचराः तेषु विषयेषु पुरुषवचांसि कथं नाम अतीन्द्रियर्थे शास्त्रमेव प्रमाणम् अस्माकं वाक्यं न प्रमाणम् तत्र एवं वदन्ति किल कपिलो यदि सर्वज्ञः कणादः कुतो न सर्वज्ञः इति किमपि प्रश्नं कुर्वन्ति ऋषयः सर्वज्ञाश्चेत् भिन्नभिन्न भिन्नम् अभिप्रायं कथं ब्रूयुः इति वेदाः प्रमाणं वेदानां विषये प्रश्नः एव नास्ति वेदानामपि पौरुषेयत्वा इतरपुरुषवचनवत् अप्रामाण्यात् भवतां मते वेदाः पौरुषेयाः वेदाः भवतां मते पौरुषेयाः भवन्ति अतः इतरपुरुषवचनवत् वेदानामपि अप्रामाण्यं भवत्येव यदि तु सृष्टिप्रलय परम्पराम् अनादिम् अङ्गीकृत्य इयं सृष्टिप्रलय परम्परा अनादिभूता इति अङ्गीकृत्य प्रतिसृष्टि सर्वेषां चैव नामानि कर्माणि च पृथक् पृथक् वेदशब्देभ्यः एवादौ पृथक् संस्थाश्च निर्ममे इति इत्यादि वचनैः ऋतुलिङ्गन्यायेन नाम प्रभाव व्यवहार वस्तुत्पत्त्या शब्दानाम् अनाद्यर्थ संबन्धानां वेदानां च नित्यत्वम् आश्रित्य प्रामाण्यम् अङ्गीक्रियते इति अत्र पश्यतु वेदानामपि प्रामाण्यं भवति नित्यत्वम् आश्रित्य प्रामाण्यम् अङ्गीक्रियते वेदानां नित्यत्वं स्वीक्रियताम् वेदानां नित्यत्वं स्वीकृत्य प्रामाण्यं यदि अङ्गीक्रियते वेदानां नित्यत्वं स्वीकृत्य प्रामाण्यं यदि अङ्गीक्रियते इत्युक्तं कोऽर्थः इति चेत् सृष्टिप्रलय परम्परा भवति सृष्टिः प्रलयः एवं परम्परा स्वीक्रियते तर्हि प्रलयः भवति अनन्तरं सृष्टिः भवति किल अनादि परम्परा इयं प्रलयानन्तरं सृष्टिः भवति चेत् काचन व्यवस्था स्यात् कथं सृष्टिर्भवति प्रलयः जातः सृष्टिर्भवति इत्युक्तौ कथं सृष्टिर्भवति प्रतिसृष्टि नाम प्रभाव व्यवहार वस्तुत्पत्त्या नाम पंक्तिका नाम प्रभाव व्यवहार तत्रैव अस्ति नाम प्रभाव व्यवहार उत्पत्त्या इति प्रभाव नाम वदामि तस्य अर्थः एवम् अस्ति प्रतिसृष्टि वस्तूनाम् उत्पत्तिः वक्तव्यं नाम प्रभाव व्यवहार वस्तुत्पत्त्या नाम प्रभाव नाम नाम्नां प्रभावो नाम उत्पत्तिः नाम्नाम् उत्पत्तिः अथवा नाम प्रभव इति स्यात् वा आचार्य नाम प्रभव इति अस्ति वा तदा नास्ति पृष्टं मया तत्र नाम प्रभाव इत्येव अस्ति वा प्रभाव इत्येव अस्ति नाम प्रभव इति तु समीचीनं नाम प्रभाव व्यवहार वस्तुत्पत्त्यः नाम किमपि तस्य अर्थः विशेषः तस्य अर्थे विशेषः कोऽपि नास्ति भिन्न भिन्न
नामानि भिन्न भिन्न व्यवहारयुक्तानि वस्तूनि जायन्ते इत्यर्थः तावदेव भिन्न भिन्न नामानि भिन्न भिन्न व्यवहारयुक्तानि वस्तूनि जायन्ते इत्यर्थः पंक्ति कथमपि योज्यतां मया तु झटिति न ज्ञायते नाम प्रभाव व्यवहार वस्तु उत्पत्त्या इति वर्तते भिन्न भिन्न नामानि भिन्न भिन्न व्यवहार अथवा नाम्नां प्रभावेण ये व्यवहाराः तादृश व्यवहारयुक्तानि वस्तूनि जायन्ते इत्यर्थः इदं तु श्रुतौ नामरूपे व्याकरवाणी इत्यस्ति किल श्रुतौ नामरूपे व्याकरवाणी इत्यस्ति किल तस्य विवरणं भिन्न भिन्न शब्दवाच्यानि भिन्न भिन्न आकारवन्ति वस्तूनि जायन्ते इति श्रुतौ उक्तं किल तस्य विवरणमिदम् अत्र पंक्तिः युक्ता वा न वा इति तु द्रष्टव्यमस्ति अस्तु अनन्तरं वदामि तत्र सृष्टि प्रलय परंपरा अनादिभूता स्वीक्रियते प्रतिसृष्टि वस्तूनि उत्पद्यन्ते तानि च वस्तूनि नाम प्रभव व्यवहार वस्तूनि भवन्ति प्रभाव इति मास्तु प्रभव इति अस्तु अर्थः एवं भवति नाम्ना वस्तूनि व्यवहारश्च जायन्ते इत्यर्थः नाम्ना व्यवहारः जायते नाम्ना वस्तु उत्पद्यते कथमिति अहं वदामि प्रभाव इति मास्तु प्रभव इति अस्तु नाम्ना प्रभवः व्यवहारः नाम्ना प्रभवः पदार्थः नाम्ना जायमानं वस्तु इति स्वीक्रियते तर्हि किमायाति शब्दानाम् अनाद्यर्थ संबद्धानां वेदानां च नित्यत्वम् आश्रित्य किं भवति सृष्टि प्रलय परंपरा अनादिभूता प्रलयो जातः पदार्थाः गताः इदानीं पदार्थानां सृष्टि कर्तव्या पदार्थानां सृष्टिः व्यवहारश्च कर्तव्यः कथं नाम्ना कर्तव्यः देवदत्त शब्द उच्चारण पूर्वकं देवदत्तस्य सृष्टिः देवदत्त शब्द उच्चारणे कृते देवदत्त विषयकं व्यवहारोऽपि प्रवर्तते शब्दोच्चारणेन उत्पत्तिर्भवति शब्दोच्चारणेन व्यवहारोऽपि भवति तत्र शब्दः कः वेदशब्दः मध्ये अत्र अनाद्यर्थः मध्ये तत्र तुल्य इति पदम् अस्ति अत्र पङ्क्तिं पठामि किमस्ति अत्र किमस्ति व्यवहारस्तूत्पत्त्या इत्यादि ऋतुलिङ्गन्यायेन तुल्य प्रभाव व्यवहार वस्तूत्पत्त्या शब्दानाम् अनाद्यर्थ तुल्य इति अस्ति तुल्य अत्र तुल्य इति नास्ति सः अर्थः मया उक्तः अनादि परंपरा सृष्टि प्रलय परंपरा अनादिभूत सृष्टि प्रलय परंपरायां किम् आयाति प्रलयो जातः पुनः सृष्टिः कर्तव्या तदानीं शब्दोच्चारण पूर्वकमेव सृष्टिः पदार्थानां शब्दोच्चारण पूर्वकमेव वस्तूनाम् उत्पत्तिः व्यवहारश्च भवतः तर्हि शब्दः कुत्र अस्ति वेदशब्दः एव अस्ति अर्थः कः आकृतिः अर्थः शब्दः नित्यः आकृतिर्नित्या परन्तु अर्थः व्यक्तिरूपाः अर्थास्तु नष्टः तर्हि अनादि अर्थ संबद्धानां वेदानां शब्दानाम् अनाद्यर्थ संबद्धानां वेदानां च नित्यत्वं पश्यतु वेदाः नित्याः घटपटादि शब्दाः अपि नित्याः घटपटादय शब्दाः लौकिक शब्दाः तेऽपि नित्याः वेदाः अपि नित्याः तर्हि प्रामाण्यं यदि अंगीक्रियते
तत्र मूलभूतवाक्यं सर्वेषाञ्चैव नामानि कर्माणि च पृथक् पृथक्। कर्माणि इत्यस्ति किल, व्यवहारः इति अस्ति किल, कर्माणि इत्युक्तं। वेदशब्देभ्य एवादौ पृथक् संस्थाश्च निर्ममे। वेदशब्दोच्चारणपूर्वकं पृथक् संस्थाश्च द्वितीयान्तशब्दः निर्ममे। तर्हि नामानि निर्ममे, कर्माणि निर्ममे, संस्थाश्च निर्ममे। अवगतं वा? अत्र संस्थानम् इत्युच्यते किल। संस्थानम् एकैकस्यापि वस्तुनः संस्थानं भवति किल। संस्थानं नाम कन्स्ट्रक्षन्, अमैप्पु इत्युच्यते अस्माकं द्राविडभाषायां। तत्र नामानि कर्माणि व्यवहारान् संस्थाश्च निर्ममे इति वेदः इदमेव पुराणवाक्यं वदति। तत्र अन्यदपि उक्तमस्ति, ऋतुलिङ्गन्यायेन तुल्यनाम इति। ऋतुलिङ्गन्यायो नाम यथर्तुषु लिङ्गेषु यथा ऋतुषु ऋतुलिङ्गेषु नानारूपाणि पर्यये दृश्यन्ते तानि तान्येव तथा भावा युगादिषु इति एकः श्लोकः। यथर्तुषु ऋतुलिङ्गेषु नानारूपाणि पर्यये दृश्यन्ते तानि तान्येव तथा भावा युगादिषु। अत्र वसन्तकालः आगच्छति, वसन्तकाले पुष्पाणि पुष्पितानि भवन्ति इति मन्यता। पुनः पुनः अनन्तर ऋतुकाले नश्यन्ति इति मन्यते। पुनः वसन्तकालः आगच्छति चेत् पुष्पन्ति किल। तद्वदेव युगादिषु भवति, चतुर्युगं भवति। तत्र ये प्रथम सर्वं भवति, नष्टं भवति, पुनः प्रलयानन्तरं पुनः आरभ्यते। पूर्वं यथा आसीत् तथैव भवति इति इदम् अयमेव ऋतुलिङ्गन्यायः इत्युच्यते। यथर्तुषु ऋतुलिङ्गेषु इति लिङ्गेषु इति वा लिङ्गानि वा, नानालिङ्गानि, यथर्तुषु ऋतुलिङ्गानि नानारूपाणि पर्यये, पर्यये नाम नाशे इत्यर्थः इति। इदं वाक्यं वेदान्ते उपात्तं पद्यमिदम् अस्तु। तथा च एवं यदि वेदानां नित्यत्वं स्वीक्रियते, वेदानां प्रामाण्यं यदि स्वीक्रियते, तथापि एकस्य प्रजापतेः संप्रदाय प्रवर्तकत्वे कृतकाशंका स्यादेव। एवं भवता उच्यते चेत् वेदानां प्रामाण्यं भवता उक्तं, वेदानां नित्यत्वम् उक्तं, तथापि प्रजापतिः प्रवर्तयति इत्युक्तं किल। एकः प्रजापतिः सर्वं प्रवर्तयति इत्यत्र संशयः भवत्येव। एकस्य प्रजापतेः संप्रदाय प्रवर्तकत्वे कृतकाशंका स्यादेव। कृतकाशंका नाम अनित्यत्वाशंका, कृतकत्वशंका इति। अथ पुनः श्वः पश्यामः।